हरेः पुलहभूषणमाश्रयन्ती वृङ्काङ्कनेव मुहुलाभरणं तमालम् अङ्गीकृताखिल विभूतिरपाङ्कलीला माङ्गल्यदास्तु मम मङ्गल देवदायाः मुक्तामुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिः दानि कदा कदानि मालातृशोर्मधुकरीव महोद्बलेया सा मे श्रियं दिशतु साहर सम्भवायाः आमीलिदाक्षमधिगम्य मुदा मुहुन्तम् आनन्दकान्तम निमेषमनङ्गतन्त्रम् आगेगरस्थित गणीनिह भस्मनेत्रम् भूत्यै भवेन्मम भुजङ्कशयाङ्कनायाः बाह्वन्तरे मधुसिदः श्रितकौस्तुभेया हारावलीश हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदाळिललितोरसि कैटपारे तारादरे स्फुरदिया दडितङ्गनेव माधुः समस्तजगदां महनीयमूर्तिः भद्राणि मे दिशद् पार्कवनन्दनायाः प्राप्तं पदं प्रथमदः खलु यत्प्रभावात् माङ्गल्यबाजी मधुमादिनी मन्मदेन मय्या बधेत् ददिहमन्तरमीक्षणार्थं मन्दालसंस महरालय गण्यकायाः विश्वामरेन्द्रपद विप्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विशोभी ईशन्निषीदद् मयि क्षणमीक्षणार्थं मिन्दीवरोदर सगोदर मिन्दिरायाः इष्टाविशिष्ट मदयोभियया दयार्द्रदृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृपीष्ट मम पुष्कर विष्टरायाः दत्यदयानुभवनो प्रवीणाम्बुदारास्मिन् अहिंसन विहङ्गसिसौ विषण्णे दुष्कर्म कर्ममपनीय शिराय दूराद् नारायण प्रणयनी नयनाम्बुवाहः गीर्देवदेदी गरुडध्वजसुन्दरीति साहम्बरीति शशिशेखरवल्लभेरी सृष्टिस्थिति प्रलयकेलिषु संस्थिताया तस्यै नमस्त्रिभुवनैः गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मबलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै सत्यै नमोऽस्तु सदभद्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तम
वल्लभायै नमोऽस्तु नाळिकानि बाननायै नमोऽस्तु दुग्धो दधिजन्मभूम्यै नमोऽस्तु सोमाम् अमृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजबीडिकायै नमोऽस्तु पूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदर वल्लभायै नमोऽस्तु गान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूद्यै नमोऽस्तु देवादिभिः रर्चितायै नमोऽस्तु नन्दात्मज वल्लभायै सम्पत्कराणि सहलेन्द्रियनन्दनानि साम्राज्यदान विभवानि सरोरुदाक्षि दत्वन्तनानि दुरिदाहरणोद्यदानि मामेवम् आदरनिशं कलयन्तु मान्ये यत्कटाक्ष समुभाषणाविधिः सेवकस्य सकलार्थसम्पदः सन्दनादि वसनाङ्गमानसैः द्वां मुरारीं हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलदमां सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिहरि प्रसीद मह्यम् दिक्कस्तिभिः कनककुम्भमुखा वसृष्टः सर्वाहिनी विमलचारु जलाप्लुदाङ्गी प्रातर्नमामि जगदां जननीमशेष लोहादिनादगृहिणी अमृताप्तिपुत्री कमले कमलाक्षवल्लभे द्वं करुणापूरतरङ्गितैः अबाङ्कैः अवलोकय माम् अहिंसनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिः अमी पिरन्वहं त्रियमयीं त्रिभुवनमातरं रमां गुणादिका गुरुधन भाग्यबाहिनः भवन्ति ते भुवि बुधभाविताक्षयाः।